शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये श्रीगणेशाय नमः। श्रीमहागणपतिसहस्रनामस्तोत्रं मुनिरुवाच कथं नाम्नां सहस्रं तं गणेशोपदिष्टवान् शिवदं तन्ममाचक्ष्वलोकानुग्रहतत्परा। ब्रह्मोवाच देवपूर्वं पुरारातिपुरत्रयजयोद्यमे अनर्चनाद् गणेशस्य जातो विघ्नाकुलक्किला मनसा स विनिर्धार्य ददृशे विघ्नकारणात् महागणपतिं भक्त्या समभ्यर्च्य यथाविधि विघ्न प्रशमनोपायम् अपृच्छद परिश्रमं संतुष्ट पूजया शंभोर्महागणपति स्वयं सर्व विघ्न प्रशमनं सर्व काम फलप्रदं ततस्तस्मै स्वयं नाम्नां सहस्रमिदं अब्रवीत्। गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रं बृहदुदरमशेषं भूतिराजं पुराणं अमरवर सुपूज्यं रक्तवर्णं सुरेशं पशुपतिसुतमीशं विघ्नराजं नमामि। श्रीगणपतिरुवाच ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिप एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लंबोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीम प्रमोद आमोद सुरानंदो मदोत्कटः हेरम्भ शंबर शंभुर्लंब कर्णो महाबलः नंदनो लंपटो भीमो मेघनादो गणं जयः विनायको विरूपाक्षो वीरशूरवरप्रदः महागणपतिर्बुद्धिप्रियक्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियसिद्धिपतिसिद्धसिद्धिविनायकः अविघ्नस्तुम्बुरुसिंहवाहनो मोहिनीप्रियः कटं कदो राजपुत्र शाकलः सम्मितो मितः कूष्माण्डसामसंभूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां ऋषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थ सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुस्सलिलः पुष्यदन्तभित् उमाङ्गकेलिकुतुकी मुक्तिदक्कुलपालनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः तदैत्यश्रीपादगत्याजितक्षितिः सद्यो जातस्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नतुष्टशमनो गुणीनादप्रतिष्ठितः सुरूपस्सर्वनेत्राधिवासो विभ्राजिनो पुरः पीताम्बरखण्डरदखण्डवैशाखसंस्थितः चित्राङ्गश्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थपुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिर्ध्वजे देवदेव स्मर प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहरदनो मृत्युं जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवत्रातो दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपजः शम्भुहास्यभुः शम्भुतेजः शिवशोकहारी गौरी सुखावहः उमाङ्गमलजलो गौरी तेजो भूस्वध्वनी भवः
मर्त्यकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धापकुप्श्रुतिः ब्रह्माण्डकुम्भश्चिद्वयोमभानः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषो अग्न्यर्कसोमदृक् गिरीन्द्रैकरदो धर्मो धर्मिष्ठः साम बृंहितः ग्रहक्षदशनो वाणी जिह्वासवनासिकः भ्रूमध्य संस्थितकरो ब्रह्मविद्यामदोतकः कुलाचलांसः सोमार्कखण्डगो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीकस्तारकानखः व्योमनाभिः श्रीहृदयो मीरुपृष्टोर्नवोदरः कुक्षिस्थयक्षगन्धर्वरक्षकिन्नरमानुषः पृथिवीकटिसृष्टिलिङ्गशैलोरुतस्रजानुकः पातालचङ्घो मुनिपात्कालाङ्गुष्ठश्रयीतनुः ज्योतिर्मण्डलनाङ्गूलो हृदयानाननिश्चलः हृत्पद्मकर्णिकाशाली वियत्केळिसरोवरः सद्भक्त्यध्याननिकटपूजावारिनिवारितः प्रतापी काश्यपो मन्ता गणकोविष्टपीबली यशस्वी धार्मिको जेता प्रथमप्रमथेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिवशोकहारी गौरी सुखावहः उमाङ्गमलजलो गौरी तेजो भूस्वध्वनीभवः मर्त्यकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धाककुप्श्रुतिः ब्रह्माण्डकुम्भश्चिद्वयोमभानः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषो अग्न्यर्कसोमदृक् गिरीन्द्रैकरदो धर्मो धर्मिष्ठः साम बृंहितः ग्रहक्षदशनो वाणी जिह्वासवनासिकः भ्रूमध्य संस्थितकरो ब्रह्मविद्यामदोतकः कुलाचलांसः सोमार्कखण्डगो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीकस्तारकानखः व्योमनाभिः श्रीहृदयो मेरुपृष्टोर्नवोदरः कुक्षिस्थयक्षगन्धर्वरक्षकिन्नरमानुषः पृथिवीकटिसृष्टिलिङ्गशैलोरुर्धस्रजानुकः पातालचङ्घो मुनिपात्कालाङ्गुष्ठश्रयीतनुः ज्योतिर्मण्डलनाङ्गूलो हृदयानाननिश्चलः हृत्पद्मकर्णिकाशाली वियत्केळिसरोवरः सद्भक्त्यध्याननिकटपूजावारिनिवारितः प्रतापी काश्यपो मन्ता गणकोविष्टपीबली यशस्वी धार्मिको जेता प्रथमप्रमथेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोद्धृतपदो ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीर्भोगदो भूषितासनः सकामदायिनी पीठस्फुरदुग्रासनाश्रयः तेजोवतीशिरोरत्नं सत्यानित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः लिपित्तमासनधारो वह्निधामत्रयालयः उन्नतप्रपदो गूढगुल्फः संवृत्तपाश्निकः मीनजङ्घश्लिष्टजानुस्थूलो रुप्रोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिप्पीनवक्षा बृहद्भुजः पीनस्कन्धकम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गस्तव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयशूर्पकर्णो निबिडमस्तकः स्तवकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटिसूत्र सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्ध सर्पराजोत्तरक्षदः रक्तो रक्ताम्बरधरो रत्नमाला विभूषणः रक्तेक्षणो रक्तकरो रक्ततालवोषु पल्लवः श्वेता श्वेताम्बरधर श्वेतमाला विभूषणः श्वेतातपत्ररुचिर श्वेतचामरवीजितः सर्वावयवसम्पूर्णः सर्व
वेदांगानि सदाचारो मीमांसान्याय विस्तरः आयुर्वेदो धनुर्वेदो गांधर्वं काव्यनाटकं वैखानसं भागवतं मानुषं पांचरात्रकं शैवं पाशुपतं कालमूर्खभैरवशासनं शाक्तं वैनायकं सौरं जैनमार्हतसंहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षः सुखं भोगो योगः सत्यमनुर्महान् स्वस्ति हुं फट् स्वथा श्रौ षट् वौ षट् वषट् समः ज्ञानं विज्ञानमानन्दो बोधः संवित् समश्यमः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीरेकवीर एकोनेकस्वरूपधृक् द्विरूपो द्विभुजो द्विक्षो द्विरदो द्विपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिकः त्रिधा मातृकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा तपत्रिरुचिरश्वेतचामरवीजितः सर्वावयवसम्पूर्णः सर्व वेदांगानि सदाचारो मीमांसान्याय विस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं वैखानसं भागवतं मानुषं पांचरात्रकं शैवं पाशुपतं कालमूर्खभैरवशासनं शाक्तं वैनायकं सौरं जैनमार्हतसंहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षः सुखं भोगो योगः सत्यमनुर्महान् स्वस्ति हुं फट् स्वथा श्रौ षट् वौ षट् वषट् समः ज्ञानं विज्ञानमानन्दो बोधः संवित् समश्यमः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीरेकवीर एकोनेकस्वरूपधृक् द्विरूपो द्विभुजो द्विक्षो द्विरदो द्विपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिकः त्रिधा मातृकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः चतुर्मुखमयोपायश्चतुर्वर्णाश्रमाश्रयः चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्य पञ्चकृत्तमः पञ्चाधार पञ्चवर्ण पञ्चाक्षरपरायणः पञ्चताल पञ्चकर पञ्चप्रणवमातृकः पञ्चब्रह्ममयस्फूर्ति पञ्चावरणवारितः पञ्चभक्षप्रिय पञ्चबाण पञ्चशिखात्मकः षट्कोणपीठ षट्चक्रधामा षड्ग्रन्थिभेदकः षडङ्गध्वान्तविध्वंसी षडङ्गुलमहाकृदः षण्मुख षण्मुख भ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्तर्कदूर षट्कर्मा षड्गुण षड्रसाश्रयः सप्तपादालचरणः सप्तद्वीपूरुमण्डलः सप्तस्वर्लोकमकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तशिगणवन्दितः सप्तछन्दोनिधिः सप्तहोत्रः सप्तस्वराश्रयः सप्ताब्धिकीलिकासारः सप्तमातृनिषेवितः सप्तच्छन्दोमोदमदः सप्तच्छन्दोमखप्रभुः अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभृत् अष्टपत्राम्बुजासनः अष्टशक्तिसमानश्रीरष्टैश्वर्यप्रवर्धनः अष्टपीठोपपीठश्रीरष्टमातृसमावृतः अष्टभैरवसेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यः विप्रियः अष्टश्रीरष्टसामश्रीरष्टैश्वर्यप्रदायकः नवनागासनाध्यासी नवनिध्यनुशासितः नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनाथमहानाथो नवनागविभूषितः नवनारायणस्तुत्यो नवदुर्गानिषेवितः नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापिविग्रहः
एकादश महारुद्रे स्तुतश्चैकादशाक्षरः द्वादश द्विदशाष्टादिदोर्दण्डास्त्रनिकेतनः त्रयोदशभिदाभिन्नो विश्वदेवाधिदैवतम् चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः चतुर्दशाद्यविद्याढ्यश्चतुर्दश जगत्पतिः साम पञ्चदश पञ्चदशीशीतांशु निर्मलः तिथि पञ्चदशाकारस्तिथ्या पञ्चदशार्चितः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः कला सप्तदशी सप्तदश सप्तदशाक्षरः अष्टादश द्वीपपतिरष्टादश पुराणकृत् अष्टादशौषधी सृष्टिरष्टादश विधिस्मृतः अष्टादशलिपिवृष्टिः समष्टिज्ञानकोविदः अष्टादशान्नसम्पत्तिरष्टादश विजातिकृत् एकविंश पुमानेकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेश सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाह्रदः षट्त्रिंशतत्त्वसम्भूतिरष्टात्रिंशत्कलात्मकः पञ्चाशद्विष्णुशक्तिश पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः पञ्चादशाक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः चतुष्षष्टिमहासिद्धियोगिनी वृन्दवन्दितः नामदेकोन पञ्चाशन्मरुद्वर्गनिरर्गलः चतुष्षष्ट्यर्थनिर्णीता चतुष्षष्टिकलानिधिः अष्टषष्टिमहातीर्थक्षेत्रभैरववन्दितः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दशतधृतिशतपत्रायतेक्षणः शतानीकशतमखः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः दशसाहस्रफणिभृत्फणिराजकृतासनः अष्टाशीतिसहस्राद्य महर्षिस्तोत्रपाठितः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः शिवोद्भवाद्यष्टकोटिवैनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः अनन्तनामानन्तश्रीरनन्तोऽनन्तसौख्यदः अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुत इति श्रीगणेशसहस्रनामस्तोत्रं सम्पूर्णम्।